ॐ श्री गणेशाय नमः। सूर्यदेव मंत्र। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन्। आनुभास्कराय नमः। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च
हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन् आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन् आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन् आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन् आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन् आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन् आनुभास्कराय नमः। ॐ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृतं च हिरण्येन सविता रथेना देवो याति भुवनानि पश्यन् आनुभास्कराय नमः।